ओं मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवृत्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इति ग्रन्थस्य वैदिकीप्रक्रिया इति प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य षष्ठस्य अध्यायस्य प्रथमः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः। अत्र सर्वादौ तावत् एकाचो द्वे प्रथमस्य इति पठिता व्यवस्था ग्रन्थकारेण स्मारिता। ततः छन्दसि वेति वक्तव्यम् इति वार्तिकं पठितं। नाम विकल्पेन एकाचो द्वे प्रथमस्य द्वित्वं वक्तव्यम् इति। अतः यो जागार इति रूपं, दाति ददाति इति भवेत् वस्तुतः, परन्तु दाति इति रूपं च तत्र साधितं। ततः तुजादीनां दीर्घोऽभ्यासस्य इति अग्रिमं सूत्रम् अस्माभिः पठितं। तुजादिगणपठितेभ्यः शब्देभ्यः पठिताः ये शब्दाः तेषाम् अभ्यासस्य विकल्पेन दीर्घः भवति छन्दसः विषये। तुजादिः आकृतिगणः इति तत्र उक्तं। प्रभरा तु तुजानः सूर्ये मामहानं दाधारयः पृथिवीं स तु तावा। इमानि उदाहरणानि दृष्टानि। ततः बहुलं छन्दसि इति सूत्रं पठितं। ह्वः सम्प्रसारणं स्यात् इत्युक्तम्। इन्द्रमाहुवे ऊतये आहुवे इति रूपम् अत्र विकल्पेन बहुलप्रवृत्त्या सम्प्रसारणस्य इदं रूपम् अत्र पठितम्। अत्र वार्तिकं पठितं। ऋचित्रेरुत्तरपदादिलोपश्छन्दसि। तस्य अर्थः अपि ग्रन्थकारेण स्वयम् उक्तः। ऋच् शब्दे परे त्रेः सम्प्रसारणम् उत्तरपदादेर्लोपश्चेति वक्तव्यम् इति त्रिचं सूक्तं। त्रिचम् इति उदाहरणं साधितं। छन्दसि किं नाम छन्दसि एव एषा व्यवस्था, अन्यथा तु लोके चिरचानि इत्यादीनि एव रूपाणि अत्र सङ्गतानि भवन्ति। ततः रयेर्मतौ बहुलम् इति वार्तिकम् अत्र पठितं। तत्र रयि शब्दस्य मतौ परतः सम्प्रसारणं स्यात् छन्दसि इति तस्य अर्थः दृष्टः। रेवान् रयिमान् पुष्टिवर्धनः एतदुदाहरणद्वयं दृष्टं। ततः सूत्रं पठितं चायः की इति। चायः की इत्यस्य तत्र चाय इति धातोः स्थाने बहुलं की इति आदेशो भवति। सूत्रस्य अर्थः मूले एव तत्र मूले अत्र नोक्तः। अत्र साक्षात् उदाहरणानि एव दत्तानि। यद्यपि चायतेर्बहुलं की इति आदेशः भवति छन्दसः विषये इति अर्थः तत्र अस्माभिः दृष्टः एव। ततः न्यन्यं निचिक्युरन्यम् इति। तत्र चिक्युः निचिक्युः इति रूपद्वयम् अस्माभिः साधितं। ततः तत्र उक्तं लिटि उसि च रूपमिदं भवति। किं चिक्युः निचिक्युः इति। ततः बहुलग्रहणानुवृत्तेर्नेः इत्युक्तम्। अग्निज्योतिर्निचाय्य इति। तत्र निचाय्य इत्यत्र बहुलग्रहणसामर्थ्यादपि की इति आदेशः न भवति। तदनन्तरम् अग्रे सूत्रमस्माभिः पठितम्। अपस्पृधेधामान् रुचुरान् रुहुश्चिच्यूषेतित्यादशाताशितमाशीराशीर्ताः एते छन्दसि निपात्यन्ते इत्युक्तं। नाम अत्र तदेव अपस्पृधेधाम् इति तिङन्तं पदम्, आनृचुः इत्यपि तिङन्तं पदम्, आनृहुः इति चिच्युषे इति तित्याज इति शाताः शितम् आशीः इत्यादीनि पदानि अत्र निपातितानि। ततः प्रकृते छन्दसः विषये एव इदं निपातनम् उक्तम्। इन्द्रश्च विष्णो यत् अपस्पृधेथां स्पर्धेर्लङि आथामि प्रत्यये अयं प्रयोगः निपातितः इति भावः। अर्कमान् रुचुः वसून्यान् रुहुः
तत्र अर्चेः अर्हेश्च लिटि उसि एतत् प्रयोगद्वयं किम् आनृचुः आनृहुः इति। ततः चिच्युषे इति अत्र च्युः लिटि धासि इदं रूपं निपात्यते। ततः यस्तित्याज त्यजेरणलीरूपं भवति तित्याज इत्युक्तं। शातास्त इन्द्रसोमाः शितानग्रहाः श्रीयपाके निष्ठायां प्रयोगः भवति। आशिरन्दुह्रे मध्यम् आशीर्तः श्रीयः एव क्विपि निष्ठायाञ्च इति कुत्र किं किं निपातितम् अस्ति एषु प्रयोगेषु इति विस्तरेण अत्र उक्तम्। ततः अग्रे अस्माभिः सूत्रं पठितं खिदेश्छन्दसि इति। तत्र खिददैन्ये इति धातोः यः एच् अस्ति तस्य स्थाने विकल्पेन आकारादेशः भवति छन्दसः विषये गम्यमाने इति सूत्रस्य अर्थः ज्ञातः। तद् मूले साक्षात् उक्तमेव खिददैन्ये अस्यै च आद्वा स्यात् चिखाद चिखेद इत्यर्थः। ततः अग्रे सूत्रं पठितमस्माभिः शीर्षंश्छन्दसि शीर्षशब्दस्य शीर्षन् स्यात् नाम शीर्षन् इति आदेशः भवति इत्युक्तं। शीर्षणः शीर्षणो जगतः। तदा वा छन्दसि विकल्पेन छन्दसि भवति किम् इति चेत् दीर्घाज्जसि ईचि च पूर्वसवर्णदीर्घः विकल्पेन भवति। तदा वाराहि वाराह्यौ प्रथमाविभक्तेः द्विवचने इदं रूपद्वयं भवति इति पूर्वसवर्णविकल्पद्वारा। मानुषीरीळते विषः मानुषीः इति रूपं दृष्टम्। उत्तरसूत्रद्वयेपि इदं वाक्यभेदेन सम्बध्यते। तेन आमि पूर्वत्वं वा स्यात् शमी च शम्यं च नाम अमि पूर्व इत्यत्र सूर्म्यं सुशिरामिव सम्प्रसारणाच्च इति पूर्वरूपमपि वा यज्यमानः यज्यमानः इति रूपद्वयम् इदं च पठितम्। ततः अग्रे सूत्रं पठितं शेष्छन्दसि बहुलम् इति। तत्र छन्दसि षि इत्यस्य बहुलं लोपः भवति लोपः स्यात् इत्युक्तं। याते गात्राणां वस्तुतः यानि इति भवति परन्तु षि इत्यस्य लोपः भवति अतः तत्र यानि इति न श्रूयते। तथा नुमः यः नकारः भवति नुमा लब्धः तस्यापि लोपः भवति। तातापिण्डानां नाम तानि तानि पिण्डानाम् इति। ततः वार्तिकं पठितम् एवन्नादिषु छन्दसि पररूपं वक्तव्यम् इति। अस्य अर्थः तदेव नाम एमन् इत्यादयः ये शब्दाः सन्ति अवर्णात् परतः एमन् इत्यादयः शब्दाः भवन्ति तर्हि पूर्वपरयोः स्थाने पररूपमेकादेशः वक्तव्यः छन्दसः विषये गम्यमाने इति। तर्हि ततः तत्र अपां त्वेमन् अपां तोद्मन् इति रूपद्वयं पठितं। ततः एतावत्पर्यन्तं वयं पठितवन्तः मूले। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन् यज्यमान इति यजेर्लटश्चानच् सार्वधातुके इति यक् आनेमुकु इति मुकु ग्रहिज्य इति सम्प्रसारणं पूर्ववैकल्पिकत्वादभावेण याते इति यानीत्यर्थः यच्छब्दात् परस्य शेर्लोपे कृते प्रत्ययलक्षणेन तिदादीनामः इति अत्वे नपुंसकस्य झलजः इति नुं सर्वनामस्थाने च इति दीर्घः न लोपः ताता इति तानि तानीत्यर्थः पूर्ववत् इति एतावत्पर्यन्तं वयं गते पाठे अत्र पठितवन्तः व्याख्याभागं पठितवन्तः। अधुना अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। अयम् अस्माकं क्रमे गतपाठः प्रथमः पाठः षष्ठस्य अध्यायस्य प्रवृत्तः वैदिकप्रक्रियायाम्। इदानीं तावत् द्वितीयः पाठः अस्मत्क्रमे अस्याः वैदिक्याः प्रक्रियायाः तत्र आरब्धः भवति। तत्र व्याख्याता सूत्रं प्रति इङ्गितं करोति भय्यप्रवय्ये। मूले पश्यामश्चेत् तत्र सूत्रं भवति भय्यप्रवय्ये च छन्दसि इति। अस्य सूत्रस्य तत्र
पदविभागं पश्यामः। भय्यप्रवय्ये इति प्रथमाविभक्तेः द्विवचनान्तं भवति। च इति अव्ययपदं भवति। छन्दसि इति छन्दस् इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं पदं भवति। तत्र भय्यश्च प्रवय्या च भय्यप्रवय्ये इतरेतरयोगद्वन्द्वः भवति। भय्यश्च प्रवय्यञ्च स्त्रीलिङ्गे अस्ति वा पुंलिङ्गे अस्ति वा नपुंसकलिङ्गे अस्ति वा प्रवय्या इति शब्दः इति उदाहरणे स्फुटीभविष्यति। व्याख्याता किं कथयति इति पश्यामः। बिभेतेः पूर्वस्य वी इत्येतस्य च यति प्रत्यये परतश्छन्दसि विषये यादेशः निपात्यते। नाम भय्य अपि च प्रवय्य इति शब्दद्वयमत्र निपात्यते इति भावः। एवं खलु। यान्तादेशः प्रकृते निपात्यते। यकारादौ प्रत्यये परतः यान्तादेशः न खलु भवति। एचोयवायावः इति खलु उच्यते। परन्तु प्रकृते यकारः तु नाम अच् परतः अपेक्षितः भवति। तादृशः तु अत्र नास्ति। अत्र तु यकारः परतः अस्ति इति कृत्वा अयादेशः न प्राप्तः, सः अत्र अयादेशः विधीयते इति भावः। सम्यक्। अग्रे कथयति। भय्य इति कृत्यलुटो बहुलम् इति अपादाने यत् मूले उक्तवान् खलु। बिभेति अस्मादिति भय्यः, एवं खलु। परन्तु वेदेव सम्यक्। तर्हि किं भवति? इम्हि भये इति धातुः भवति खलु। भी ततः यत् इति प्रत्ययः। भी य धातोः गुणः भे य ततः प्रकृतसूत्रेण यान्तादेशनिपातनं क्रियते। भय य अर्थात् अयादेशः निपात्यते। भय य भय्य इति भवति। तर्हि कृतिरुडो बहुलम् इत्यनेन अपादाने यत् प्रत्ययः प्रकृते भवति इति व्याख्यात्रा उच्यते। अग्रे कथयति। वेत्तेः प्रवय्या इति स्त्रियामेव निपातनम्। एवं खलु। नाम स्त्रियामिदं निपातनं वर्तते। अतः भय्यश्च प्रवय्या च इत्येवमेव अत्र विग्रहः अस्माभिः कर्तव्यो भवति। प्रवेयमिति अन्यत्र। प्रवेयमिति तु पृथक्, प्रवय्या इति अत्र भवति। तर्हि प्रवय्या इत्यत्र तद् प्र उपसर्गपूर्वकतया वी धातुः भवति। तस्मात् यत् इति प्रत्ययः भवति अचो यत् इत्यनेन। अतः प्रवीय धातोः गुणः प्रवेय ततः अयादेशः प्रकृते भवति। प्रवय्य प्रवय्य स्त्रीत्वविवक्षायां ताप् भवति। प्रवय्या इति अत्र तावन्तः यान्तादेशोपेतः अयं प्रयोगः वैदिकः अत्र निपात्यते। छन्दसि किं भेयं प्रवेयं लोकस्य यदि विषयः अस्ति तर्हि तत्र तु यान्तादेशो न भवति। सः एकारः तथैव तिष्ठति। भेयं प्रवेयम् इत्येव प्रयुज्यते। सम्यक्। इति छन्दसि इति दलस्य प्रयोजनं प्रकृते उक्तम्। अत्र अग्रे वार्तिकम् अस्ति। हृदय्या उपसङ्ख्यानम् इत्यस्ति। नाम वेदे हृदय्या इति शब्दस्यापि उपसङ्ख्यानं कर्तव्यम्। अग्रे कथयति। अकारस्यायादेशः इति कः प्रयोगः? हृदय्या इत्येव। हृदये भवा हृदय्या आपः इति। तर्हि प्रकृते हृदये भवाः इति क्षन्तव्यः। हृदये भवाः वस्तुतः प्रयोगः हृदय्या क्षन्तव्यः। हृदय्या इति नास्ति, हृदय्या इति। ह्रद इति शब्दः वर्तते। तर्हि हृदये भवाः इत्येतस्मिन् अर्थे हृदय्या उपसङ्ख्यानम् इत्यनेन एव वार्तिकेन यत् इति प्रत्ययः हृद इति शब्दात् अयं प्रातिपदिकात् अयं शब्दः अयं प्रत्ययः। अपि च यः शब्दः वर्तते तस्य अकारः यः वर्तते तस्य अकारस्य आयादेशः क्षन्तव्यः अयादेशः भवति। हृदय्य य हृदय्या
स्त्रीत्वविवक्षायाण्टापि सति हृदय्या इति प्रयोगः अत्र सिद्धो भवति। सम्यक् इति अस्ति। इदानीम् अग्रे अग्रिमं सूत्रं वयं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। प्रथमपादस्य इदं सूत्रमत्र उच्यमानं वर्तते। व्याख्याता प्रकृत्या इति उक्त्वा इङ्गितं करोति। मूले सूत्रं वयं पश्यामश्चेत् प्रकृत्यान्तः पादमव्यपरे इति दृश्यते सूत्रं। तत्र प्रकृत्या इति तृतीयाविभक्तेः एकवचनान्तम् इदं पदं भवति। अन्तःपादं प्रकृत्या अन्तःपादम् इति अव्ययं भवति। अव्ययीसमासः अत्र भवति। तद् व्याख्याता कथयति पश्यन्तु। पादस्य मध्ये इत्यन्तः पादम् इत्यव्ययी भावः। सम्यक् यथा दिशोः मध्ये अपदिशम् इति खलु साधितं पूर्वम्। अतः अव्ययं विभक्ति इति योगविभागद्वारा प्रकृते समासः वक्तव्यः भवति इति। सम्यक्। ततः कथयति अन्तर् इति अव्ययम् अधिकरणशक्तिप्रधानं मध्यम् आख्याति। किम् अन्तर् इति अव्ययम् अन्तःपादमव्यपरे नाम मध्यार्थे अत्र अन्तर् इति अव्ययं प्रयुक्तं वर्तते इति। समासः तु स एव नाम युक्त्या योगविभागेन समासः उच्यते। पादश्चेह ऋक्पाद एव गृह्यते न श्लोकस्य। वा छन्दसि इत्यतः मण्डूकप्लूत्या छन्दसि इति वर्तते। तेनास्य वैदिकत्वं सम्पद्यते इत्याशयेन ऋक्पादमध्यस्थ इति। एवं खलु। अतः छन्दसः एव अयम् अत्र विषयः उच्यमानः अस्ति इत्यपि अस्माभिः न विस्मर्तव्यम्। तत्र तर्हि मूलसूत्रार्थः द्रष्टव्यः। ऋक्पादमध्यस्थः एङ् प्रकृत्या स्यात् अतिपरे न तु वकार यकार परे अति। एवं खलु। तत्र इतोपि अत्र विग्रहः द्रष्टव्यः। नाम अव्यपरे सप्तमीविभक्तेः एकवचनान्तम् एतद् भवति। पादस्य मध्ये इति अस्वपदविग्रहः इति उक्तमेव। नाम तस्य अत्र अव्ययीभावः भवति। परन्तु प्रकृते अव्यपरे इत्यस्य विग्रहः विशेषेण द्रष्टव्यः। वच यश्च व्यौ तौ परौ यस्मात् सः व्यपरः। सम्यक्। न व्यपरः अव्यपरः तस्मिन् अव्यपरे नैतत्पुरुषसमासः अन्ततः भवति। एङः पदान्तादित्यतः एङः इत्यनुवर्तते। एवं खलु। तच्च अत्र प्रथमान्ततया लभ्यते। अति इत्यस्यापि अनुवर्तनं भवति। सम्यक्। तदेव व्याख्याता कथयति। एङः पदान्तादति सूत्राद् एङः इति पञ्चम्यन्तम् अनुवृत्तं प्रथमया विपरिणम्यते। अन्यस्य कार्यणः असम्भवात् इति अभिप्रेत्य आह एङ् प्रकृत्या इति। सन्धिरूपं विकारं न याति इत्यर्थः। नाम सन्धिरूपं विकारं न प्राप्नोति एङ्। सः कीदृशः एङ् इति चेत् ऋक्पादमध्यस्थः एङ् प्रकृत्या स्यात् अतिपरे नाम अकारः अपि परतः अपेक्षितः। न तु वकारयकारपरे अति नाम परतः तस्मात् एङः परतः तादृशः अकारः न भवेत् यस्मादपि परतः वकारः वा यकारः वा भवति। सम्यक्। इति अयं विषयः अत्र स्फुटतया अवधेयः। सम्यक्। इदानीं प्रकृते उदाहरणानि पश्यामः। उप्रत्ययान्तो अध्वरमिति एङः पदान्तादिति
इति प्राप्तम् उप्रत्ययान्तो अध्वरं तर्हि उप्रत्ययान्तोध्वरम् इति भवेत् एवं खलु अतः प्रकृते एङ्गपदान्तादिति पूर्वरूपं प्राप्तं परन्तु प्रकृतसूत्रेण प्रकृतिभावः कृतः अतः उपप्रयन्तो क्षन्तव्यं मया उदाहरणपठने महान् प्रमादः कृतः उपप्रयन्तो अध्वरं तर्हि उपप्रयन्तोध्वरम् इति न भवति उपप्रयन्तो अध्वरम् इत्येव भवति इति अत्र विशेषः वर्तते वस्तुतः आम् एङः पदान्तात् अतिपरतः सत्यं पूर्वरूपस्य प्राप्तिः भवति खलु ततः अपि आदौ वस्तुतः एचोयवायावः इत्यनेन अवादेशः प्राप्तः भवति तस्य अपवादं पूर्वरूपं भवति तस्यापि वादः अत्र प्रकृतिभावद्वारा क्रियते सन्धिकार्यं न भवति इत्यर्थः सम्यक् इति सुजाते अश्वसूनृते अत्रापि तथैव सुजाते अश्व अत्रापि वस्तुतः पूर्वरूपं प्राप्तं सुजातेष्वसूनृते इति वस्तुतः स्यात् परन्तु तथा न अत्र प्रकृतिभावः अपेक्षितः यतोहि ऋक्पादः वर्तते तस्य मध्यस्थः च नाम अन्तःपादम् अयं च विषयः वर्तते इति उदाहरणद्वयम् उपस्थाप्य ततः इदानीं दलकृत्यम् उपस्थापयति पृच्छति व्याख्यातः कथयति अन्तःपादं किमिति मूले उक्तं खलु अन्तःपादं किं नाम अन्तःपादमिति कुतः उच्यते सम्यक् एतास एतेर्चन्ति इति अस्ति तर्हि प्रकृते एतेर्चन्ति इत्यत्र पूर्वरूपम् अस्ति अत्र प्रकृतिभावः न जातः कथयति ऋचीत्येव किन्नोक्तमित्यर्थः नाम इदं वाक्यं मध्ये अन्तःपादं न वर्तते पादस्य अन्ते वर्तते क्वचित् इति कृत्वा प्रकृते तत्र प्रकृतिभावः न भवति अपि तु पूर्वरूपमेव भवति इति व्याख्याता तु कथयति ऋचि इत्येव किं नोक्तमित्यर्थः नाम ऋचि इत्येव कुतः नोच्यते अन्तःपादमिति कुतः उच्यते तर्हि तत्र इदमेव अस्ति अन्तःपादम् एतदर्थं न उच्यते तन्नाम तर्हि ऋचि क्वापि मध्ये आरम्भे वा अन्ते वा क्वापि वा तत्र तर्हि पूर्वरूपापत्तिः भवेत् इति भावः एतेर्चन्ति इति कथयति अग्रे समग्रमेव मन्त्रं यच्छन्नस्ति वा इति व्याख्याता कयामती कुत एतास एतेर्चन्ति शूषणं वृषणो वसूया इति अत्र एते इति पादस्य अन्ते एते एतावत्पर्यन्तं पादपरिसमाप्तिः भवति इति भावः पादस्य अन्ते एङ् अस्ति अकश्च परस्य पादस्य आदौ इति तन्निमित्तिनिमित्तयोः पादमध्यस्थत्वमिति सत्यपि ऋक्त्वे प्रकृतिभावः पुनः एतां पंक्तिं पठामि कयामति एतास एते अर्चन्ति शूषणं वृषणो वसूया इति अत्र पादद्वयमस्ति पश्यन्तु कयामति कुत एतास एते अर्चन्ति शुष्णं वृषणो वसूया किं कथयति अत्र एते इति पादस्य अन्ते एङ् अस्ति एते इत्यस्य एकारः यः अस्ति सः एङ् रूपः अस्ति सम्यक् अकश्च इति जातमस्ति सः पाठदोषः अस्ति मया अन्यत्रापि पाठः दृष्टः अकारश्च इत्यस्ति अकारश्च परस्य पादस्य नाम अर्चन्ति इति अपरः यः पादः वर्तते तस्य अयम् अकारः वर्तते इति तन्निमित्तनिमित्तयोः एवं खलु निमित्तिनिमित्तयोः नाम एकारः अपेक्षितः अकारश्च अपेक्षितः पादमध्यस्थत्वमिति सत्यपि ऋक्त्वे प्रकृतिभावः नाम सः एङ् अपि च परतः अत् सः तु पादमध्ये अपेक्षितः अत्र तु तथा नास्ति अत्र तु पादस्य अन्ते अस्ति निमित्तं च परतः वर्तते कः
हकारः नाम अपरस्य पादस्य आरम्भे वर्तते। अतः सत्यपि रिक्त्वे नाम रिक्त्वम् अस्य अस्ति, तथापि प्रकृते प्रकृतिभावः न भवति। आं पादमध्ये यदि भवति, अन्तःपादं यदि भवति, यथा उदाहरणानि दृष्टान्येव, तत्र तु प्रकृतिभावः भवत्येव इति भावः। सम्यक् इति अस्ति विषयः। अग्रे अव्यपरे किं ते वदन् इत्यस्ति। ते अवदन् इति भवति। तर्हि प्रकृते एकारात् परतः अकारः अपि अस्ति, अन्तः पादमपि इदं पदं एतत् पदद्वयं वर्तते। परन्तु वकारात् परतः क्षन्तव्यम्, अकारात् परतः अकारः वकारः वर्तते। पुनः वदामि, अकारात् परतः वकारः वर्तते। तत्तु अव्यपरे इति निषेधकारणात् निमित्तत्वेन परिगणयितुं न शक्यते एतादृशः अकारः, यस्मात् अकारात् परतः वकारः भवति। अतः प्रकृते प्रकृतिभावः न भवति, अपि तु पूर्वरूपमेव भवति। ते वदन् इत्येव भवति इति भावः। अयम् अत्र कश्चन विशेषः अवगन्तव्यः। अग्रिमं सूत्रमधुना पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। अव्यात् इत्युक्त्वा मूले पश्यामश्चेत् तत्र सूत्रं दृश्यते। क्षन्तव्यः पुनः वदामि, अव्यादवद्यादवक्रमुरव्रतायमवन्त्ववस्युषु च इति भवति। तत्र पदच्छेदं कुर्मश्चेत् वस्तुतः एकमेव पदं भवति। तदेव व्याख्याता कथयति, येषाम् अनुकरणत्वात् सुबन्तेन समासः। नाम अनुकरणत्वम् अत्र स्वीक्रियते। यथा अव्यात्, अवद्यात्, क्रमुः, अव्रतः, ततः अव्यात्, अवद्यात्, अवक्रमु, अव्रत, अयम्, अवन्तु, अवस्यु। अत्र कानिचन सुबन्तपदानि सन्ति, कानिचन तिङन्तपदानि सन्ति। एतेषामेव अत्र समासत्वेन सप्तमीविभक्तेः बहुवचनान्तता उच्यते। कथं विग्रहः? अव्यात् च, अवद्यात् च, अवक्रमुश्च, अव्रतश्च, अयञ्च, अवन्तुश्च, अवस्युश्च, अव्यादवद्यादवक्रमुरव्रतायमवन्त्ववस्यवस्तेषु। क्षन्तव्यः, अव्यादवद्यादवक्रमुरव्रतायमवन्त्ववः अन्त्ववस्यवः तेषु। अन्तिमशब्दः अत्र अवस्यु इत्यपि ग्राह्यः। अव्यादवद्यादवक्रमुरव्रतायमवन्त्ववस्युषु, एवम् इतरेतरयोः अत्र अवगन्तव्यः। प्रकृत्यान्तःपादमव्यपरे इत्यतः अन्तःपादम् इति विहाय प्रकृत्या अव्यपरे एङः पदान्तात् इति सूत्रात् पदान्तात् इति त्यक्त्वा एङः अति एतच्च द्वयं वा छन्दसि इत्यतः छन्दसि इति च अनुवर्तते। समीचीनं। तर्हि प्रकृते कः सूत्रस्य अर्थः भवति इति द्रष्टव्यं। मूले किं कथ्यते? येषु व्यपरे अप्यति एङ् प्रकृत्या इति। नाम प्रकृते ये ये शब्दाः परिगणिताः तेषु व्यपरे नाम वकारः यकारः वा अकारात् परतः यदि भवति, तदा अपि एङ् यः वर्तते सः प्रकृत्या तिष्ठति इति सूत्रस्य अर्थः। नाम प्रकृतिभावः भवत्येव इति भावः। एङः परतः अकारः एङः परतः यः अकारः, तस्मात् परतः वकारः अस्ति, यकारः अस्ति अथवा नास्ति, उभयथा अपि नाम प्रकृते
प्रकृतिभावः भवत्येव इति भावः। पश्यामः किं कथयति व्याख्याता। वसुभिर्नो अव्यात् इति आदौ मूले उक्तं खलु। वसुभिर्नो अव्या नाम अव्यात् इति उदाहरणम् उच्यमानं वर्तते। कथयति अव्यात् येषाम् अनुकरणत्वात् सुबन्तेन समासः। अस्तु, एतत् पठितम्। अग्रे पश्यामः व्याख्यायाम्। अवरक्षणे आशीर्लिङ् अवद्यात् इति पञ्चम्येकवचनान्तम् इति कथयति। परन्तु पूर्वं किमस्ति, अव्यात् इति अस्ति। नाम अव्यात् इत्यत्र पञ्चमी नाम आशीर्लिङ् लकारः वर्तते। धातुः कः, अव् इति प्रथमस्य विषयस्य इति प्रथमस्य शब्दस्य विषये व्याख्याता उक्तवान्। द्वितीयशब्दः वर्तते अवद्यात्। तत्र कथयति अवद्यात् इति पञ्चम्येकवचनान्तम्। अवक्रमु शब्दविषये कथयति व्याख्याता। अवक्रमुः इव इति अवपूर्वस्य क्रमेर्लिट्यसि। अवक्रम लिटि लिट्यसि द्विर्वचनप्रकरणे छन्दसि वा वचनमिति द्विर्वचनाभावे रूपं लिट्युसि इति वक्तव्यं खलु। अवक्रमुः उस् लिटः स्थाने तत् उस् इति आदेशः भवति खलु। अतः लिट्यसि इति न स्यात्, लिट्युसि इति भवेत्। एवं खलु। केचित्तु अवचक्रमुरिति सूत्रे कृतं द्विर्वचनं ये पठन्ति तेषाम् उदाहरणं मृग्यं। नाम तेषां कुत्र उदाहरणं वा वाङ्मये प्रयुक्तं वर्तते तत्तु द्रष्टव्यं, चिन्तनीयम् इति कथयति। बहुर्चास्तावद् अवक्रमुरित्यधीयते। ते अवक्रमः इत्येव पठन्ति इति अस्य अभिप्रायः। एतावदुक्त्वा व्याख्याता तु अव्रता इति एतस्य शब्दस्य विषये कथयन्नस्ति। ततः पूर्वं यानि उदाहरणानि उक्तानि सन्ति तानि उदाहरणानि वयं क्रमशः तत्र मूलेपि पठामः। वसुभिर्नो अव्यात्, नो अव्यात् इत्यस्ति खलु। अपि च प्रकृतसूत्रेण वस्तुतः अस्माभिः किं क्रियमाणमस्ति, प्रकृतसूत्रेण प्रकृतिभावः अस्माभिः क्रियमाणः अस्ति, तच्च न विस्मर्तव्यम्। अतः नो अव्यात् इत्यत्र अकारात् परतः प्रकृते बकारः अस्ति चेदपि प्रकृतिभावः भवत्येव इत्यस्ति। केन अव्यादवद्यादवक्रमुरव्रतायमवन्त्ववस्युषु च इत्यनेन सूत्रेण। मा शिवासो अवक्रमुः इति। तर्हि प्रकृते मा शिवासो ततः पूर्वमन्यदपि उदाहरणमस्ति खलु। मित्रमहो अवद्यात्, मित्रम् अहो अवद्यात्। तर्हि प्रकृतेपि सा एव व्यवस्था। नाम अहो एतस्मात् परतः नाम ओ इति पदे वर्तते एं, तस्मात् परतः अवद्यात् इत्यस्य अकारः वर्तते। अतः प्रकृते पूर्वरूपं तत्र न भवति, प्रकृतिभावः एव भवति इति भावः प्रकृतसूत्रेण। कः अग्रिमः शब्दः, अवक्रमु। सम्यक्। तस्य उदाहरणं दीयते मा शिवासो अवक्रमुः। अत्रापि शिवासो अवक्रमुः, अत्रापि प्रकृतिभावः पूर्वरूपं प्राप्तं भवति, परन्तु प्रकृतिभावेन अत्र निवृत्तिः जायते। तेनो अव्रता इति अग्रे अस्ति। नो अव्रता व्याख्याता अत्र कथयति। वृङ् वृञो वृङ् धातुः व्रीङ् धातुः च मन्त्रे घसः वर्णे मन्त्रे घसः वर्ण इत्यादि सूत्रं पूर्वं पठितं खलु। इति चिलेर् लुक् आत्मनेपदेषु इति झस्य अदादेशः इति रूपसिद्धिः उच्यमाना वर्तते। प्रयोगः कः, अव्रता। रूपसिद्धिः पूर्वम् अस्माभिः पठिता वर्तते। अतः प्रकृतेपि नो अव्रता इत्यत्र पूर्वरूपं न जातं, प्रकृतिभावः एव जातः। अग्रे शतधारो अयं मणिः इति। शतधारो अयं मणिः। अयम् इति व्याख्याता कथयति। इदमः सौ इदोय पुंसि एवं खलु। अयमित्यस्य पूर्वम् अस्माभिः
रूपसिद्धिः कृता एव वर्तते। अतः प्रकृते अपि शतधारो अयम् इत्यत्र पूर्वरूपं न भवति, अपि तु प्रकृतिभावः एव भवति इति भावः। तेनो अवन्तु, अयम् अवन्तु, अयमेतदनन्तरम् अवन्तु इति शब्दः खलु वर्तते, अतः तद्विषये एतद् उच्यते। अतः तेनो अवन्तु नोवन्तु इत्यवस्थायां प्रकृते पररूपं नाम प्रकृतिभावः भवति, ततः पूर्वरूपं प्राप्तं भवति, परन्तु प्रकृते प्रकृतिभावः एव भवति इति। सम्यक्। ततः अवन्तु, तेनो अवन्तु इति जातं खलु। न तेनो अवन्तु इत्यस्य व्याख्याता कथयति अवतेर्लोट् अवन्तु, अन्तिमशब्दः भवति तत्र सूत्रे। अवस्य किं भवति, अवस्यु इति व्याख्याता कथयति अवेरसुन् औणादिकः, असुन् इति प्रत्ययः भवति। तर्हि अवस् अव अस् अवस् इति जायते खलु, ततः क्यच् क्य नाम आचारादि अर्थे आचाराद्यर्थे कश्चन क्यच् अत्र भवति। क्यात् छन्दसि इति उः उः नाम उ इति प्रत्ययः भवति। एवं रीत्या अवस्यु इति शब्दः सिद्धः भवति इति भावः। कुशिकासो अवस्यवः, तर्हि कुशिकासो अवस्यवः इत्यत्रापि पूर्वरूपं प्राप्तं भवति, परन्तु तत्र तन्नाम प्रकृतिभावः प्रकृतसूत्रेण भवति इति विशेषः। समीचीनम्। अग्रे किमस्ति मूले कश्चन विशेषः उच्यमानः अस्ति, पठामः। यद्यपि बह्वृचैः तेनोवन्तु रथतूः सोऽयमगात् तेरुणेभिः इत्यादौ प्रकृतिभावः न क्रियते, तथापि बाहुलकात् समाधेयम्। नाम बह्वृचाः ये वर्तन्ते वैदिकाः, तैः येषु प्रयोगेषु केषु एकः प्रयोगः अस्ति नोवन्तु रथतूः। तर्हि सूत्रद्वारा तु अत्र प्रकृतिभावः वस्तुतः भवेत्, परन्तु तैः न क्रियते, नोवन्तु इत्येव उच्यते। ततः सोऽयमगात्, अत्रापि प्रकृतिभावः न कृतः वर्तते। तेरुणेभिः, ते अरुणेभिः, अत्रापि प्रकृतिभावः दृश्यते वा न वा? इत्यादौ प्रकृतिभावः न, क्षन्तव्य इत्यत्रापि पूर्वरूपं दृश्यते, तथापि इत्यादौ येषु प्रयोगेषु प्रकृतिभावः न क्रियते, तथापि बाहुलकात् समाधेयम्। बाहुल प्रकृत्या अत्र समाधानं कर्तव्यम् इति भावः। नाम तत्र सर्वत्रापि वैदिकप्रक्रियायां बहुलत्वेनैव वस्तुतः विधिनां प्रवृत्तिः भवति। अतः क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचित् अप्रवृत्तिः इति कृत्वा प्रकृते अयं विषयः समाधेयः। बहुलं छन्दसि इति बहुलग्रहणात् क्वापि किमपि भवितुम् अर्हति। यद्यपि अस्मिन् सूत्रे तत्र बहुलम् अनुवृत्त्या लभ्यते वा न वा इति तु चिन्तनीयमस्ति। वा छन्दसि इत्यनेन छन्दसि इति तु आयाति, परन्तु बहुलम् इति लभ्यते वा इति चिन्तनीयं। तथापि सर्वे विधयः छन्दसि विकल्प्यन्ते इत्यपि कश्चन न्यायः वर्तते एव खलु इति कारणात् प्रकृतेपि एषः विकल्पः अस्माभिः उपस्थाप्यते। अथवा अप्रवृत्तिः नाम पूर्वरूपस्य प्रकृते अप्रवृत्तिः उच्यते। सम्यक्। इति अस्ति कश्चन विशेषः अत्र। एतावान् विचारः अत्र। ततः पूर्वं इतोपि एका पङ्क्तिः अस्ति मूले। प्रातिशाख्ये तु वाचनिक एव अयम् अर्थः। नाम अयं विषयः प्रातिशाख्येषु वाचनिकः नाम उक्तः वर्तते, वचनरूपेण दृश्यते। अतः प्रातिशाख्यग्रन्थे उक्तविषयानुसारम् अपि नाम तत्र विशेषेण कोऽपि किमपि सूत्रम् अथवा नियमः तथा न, सामान्येन एषः विषयः तत्र वचनत्वेन उक्तः वर्तते इति भावः। नाम
प्रकृते बाहुलकादेव प्रकृतिभावः भावः नाम प्रकृतिभावः न भवति। बहुरुचैः केचन प्रयोगाः ये क्रियन्ते तेषु इति भावः। सम्यक्। इदानीम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रमपि प्रकृतिभावसम्बद्धमेव वर्तते। मूले व्याख्यायां च सूत्रं दृश्यते। यजुष्युरः इति। यजुषि इति यजुषि इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं भवति। उरः इति प्रथमान्तं भवति। प्रकृत्यान्तः पादमव्यपरे इत्यतः प्रकृत्या इत्यनुवर्तते। एङः पदान्तादति इत्यतः एङः अति इति च अनुवर्तते। तत्र सूत्रार्थः मूले स्पष्टः उक्तः वर्तते। उरशब्दः एङन्तः अति प्रकृत्या यजुषि। उरस् इति यः शब्दः वर्तते सः एङन्तः अति अकारे परतः प्रकृत्या नाम प्रकृतिभावेन तिष्ठति यजुषि यजुर्वेदे विषये गम्यमाने। उदाहरणं पश्य। उरो अन्तरिक्षम् इति। उरो अन्तरिक्षमिति व्याख्यातः कथयति अग्रे कथयति नन्वत्र प्रकृत्यान्तः पादमव्यपरे इत्यनेनैव सिद्धे व्यर्थोऽयं योग इत्याशङ्क्याः यजुषि पादाभावादित्यादि। अस्तु, ततः पूर्वम् उरो अन्तरिक्षम् इति खलु उक्तम्। अत्र उरो इत्यस्य सिद्धिः कथं? उरसि इति शब्दः भवति। तस्य ससजुषोरुः इत्यनेन रुत्वम् अतोरोरुप्लुदादुप्लुद इत्यनेन उत्वम् आदगुणः इत्यनेन गुणः उरो अन्तरिक्षमिति स्थिते। वान्तादेशम् एचोयवायावः इति प्रबाध्य एङः पदान्तादित्यनेन पूर्वरूपं प्राप्तं, परन्तु यजुष्युरः इत्यनेन प्रकृते किमुक्तं नाम उरशब्दः एङन्तः अति प्रकृत्या यजुषि प्रकृतित्वेन तिष्ठति इति। अतः प्रकृते प्रकृतिभावः भवत्येव सन्धिकार्यं न भवति। उरो अन्तरिक्षम् इत्येव भवति इति भावः। सम्यक्। तर्हि किमुक्तं? व्यर्थोऽयं योगः कुतः इत्याशङ्क्याः यजुषि पादाभावादिति। मूले पश्यामः। यजुषि पादाभावात् अनन्तः पादार्थं वचनं। नाम एषः किं कथयति नाम यजुषि यजुर्वेदे पादाः न भवन्ति मन्त्रेषु। ते पादेषु बद्धाः न भवन्ति ते मन्त्राः। ते वाक्येषु नाम गद्ये उपनिबद्धाः ते सन्ति। अतः पादाभावात् प्रकृते अनन्तः पादार्थं वचनमिदं। नाम अनन्तः पादार्थं अनन्तः पादविषये यजुर्वेदे गम्यमाने उरसशब्दस्य एवं प्रकृतिभावः भवतु, तदर्थम् इदं वचनं कृतं वर्तते इति भावः। सम्यक्। इति अस्मिन् सूत्रे अयं कश्चन अत्र विशेषः भवति। इदानीम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। कथयति आपो जुषाणो। मूले पश्यामश्चेत् आपो जुषाणो वृष्णो वर्षिष्ठेऽम्बेऽम्बालेऽम्बिके पूर्वे इति भवति सूत्रम्। तत्र आपः इति जस्प्रत्ययान्तस्य अनुकरणं भवति। सम्यक्। जुषाणः इति सुप्रत्ययान्तस्य अनुकरणम् अस्ति। प्रथमविभक्तेः एकवचने भवति खलु। वृषणः इति शस्प्रत्ययान्तस्य अनुकरणं वर्तते। वर्षिष्ठे इति सप्तम्यन्तस्य अनुकरणं सूत्रे कृतं वर्तते। अम्बे इति सम्बोधनान्तस्य अनुकरणं वर्तते। अम्बाले इत्यपि सम्बोधनान्तस्य अनुकरणम् अस्ति। अम्बिके इत्यपि सम्बोधनान्तस्य अनुकरणम्। अम्बाले अम्बिके इत्यपि सम्बोधनान्तस्य अनुकरणं वर्तते। नैव, अम्बिके पूर्वे इति एकमेव पदं वा पश्यामः। पूर्वे इत्यस्य ग्रहणं कुतः इत्यपि पश्यामः। अम्बे अम्बाले अम्बिके पूर्वे एतद् पृथक् पृथक् एव स्यात्। तथा चेत्
प्रकृते अम्बिके पूर्वे इति निपातनात् ग्रहणं कर्तव्यं स्यात्। पश्यामः, स्पष्टीभविष्यति। व्याख्याता किं कथयति इति पश्यामः। आपो जुषाणो आपो इत्यादीनि पृथक्पदान्यनुकरणानि विभक्तिस्तु अनुकार्यानुकरणयोः भेदस्य अविवक्षत्वान्न भवति। अत्र अनुकरणमात्रमेव कृतं वर्तते प्रकृते, अतः तत्र अनुकार्य अनुकरणयोः भेदस्य अविवक्षत्वात्, नाम अनुकार्यस्य अनुकरणस्य च अत्र भेदः नास्ति। नाम यस्य शब्दस्य अनुकरणं क्रियते तद् तत्र अनुकार्यरूपं भवति, एवं खलु। अतः तयोः भेदकारणात् प्रकृते भेदस्य अविवक्षाकारणात् प्रकृते विभक्तिनिर्देशः न क्रियते इति भावः। शब्दाः केवलमत्र अनुकृत्य लिखिताः वर्तन्ते इति भावः। कथयति अविवक्षत्वान्न भवति सुपांसुलुक् इति विभक्तेः लुग्वा। सुपांसुलुक् पूर्वसवर्णाच्छयाटाड्यजालः इत्यनेन वा प्रकृते शब्देषु या अनुकृतात् शब्दात् या विभक्तिः अत्र स्यात् तस्याः विभक्तेः सुपांसुलुक् पूर्वसवर्णाच्छयाटाड्यजालः इत्यनेन तत्र लुग्वा अवगन्तव्यः। अग्रे कथयति अम्बिके पूर्वे इति एतदपि अनुकरणमेव। तत्र प्रथमं जसन्तम् अनुकरणं किम् अम्बिके, एवं खलु। द्वितीयं एषु शब्देषु अम्बिके पूर्वे इत्यत्र न, अम्बिके पूर्वे इत्यत्र प्रथमः शब्दः कः आपः, तज्जसन्तम् अनुकरणं। द्वितीयं स्वन्तम् अर्थात् सुप्रत्ययान्तं। तृतीयं शसन्तं। चतुर्थं ण्यन्तम् इतरे सम्बुध्यन्ते। अन्ये ये केपि सन्ति ते सम्बुध्यन्ते, नाम सम्बुद्धिः अन्ते एकवचनं सम्बुद्धिः भवति खलु, अन्ते वर्तते येषां, तादृशाः अन्ये शब्दाः अत्र पठिताः वर्तन्ते इति भावः। अग्रे व्याख्याता कथयति आपो जुषाणो वृषणो वृषिष्ठे इत्येते शब्दाः अम्बिके शब्दात् पूर्वौ यौ अम्बे अम्बाले शब्दौ तौ च अतिपरतः प्रकृत्या स्युः। मूले उक्तं खलु यजुषि अतिप्रकृत्या, नाम यजुर्वेदे अकारे परतः प्रकृत्या भवन्ति एते शब्दाः सर्वेपि इति भावः। नाम प्रकृतिभावः अत्र उच्यमानः वर्तते इति अर्थः। एकवारम् इतोपि अत्र अवधानेन अस्माभिः सूत्रार्थः द्रष्टव्यः। किं कथयति नाम आपो जुषाणो वृषणो वृषिष्ठे इत्येते शब्दाः अम्बिके शब्दात् पूर्वौ यौ एते शब्दाः, तदनन्तरम् अम्बिके शब्दात् पूर्वौ यौ अम्बे अम्बाले शब्दौ, एवं खलु। अम्बे अम्बाले अम्बिके पूर्वे, नाम अम्बिके इति शब्दः परतः अपेक्षितः, ततः पूर्वम् अम्बे अपि च अम्बाले इति यौ द्वौ शब्दौ तौ अतिपरतः प्रकृत्या स्युः। नाम अकारः यदि परतः भवति तदा प्रकृतिभावः भवति इति ईषदत्र सूत्रस्य रहस्यं स्फुटम् अभूत्। इतोपि उदाहरणानि यदा अस्माभिः अत्र द्रक्ष्यन्ते तदा पूर्णतया अपि प्रकृते स्पष्टता भविष्यति। अतः एवं प्रकृतिभावः अत्र अवगन्तव्यः, नाम सूत्रार्थः एवम् अवगन्तव्यः। क्रमशः एकैकम् उदाहरणम् आदाय चिन्तनं करिष्यामः। आपो अस्मान्मातरः इत्यस्ति खलु। आपो जस् अस्ति, तदेव ऋत्वम् उत्वं गुणः पूर्वरूपं प्राप्तं, परन्तु प्रकृतिसूत्रेण प्रकृतिभावः भवति। अतः आपोऽस्मान्मातरः इति न भवति, अपि तु आपो अस्मान्मातरः इत्येव भवति इति भावः। ततः अग्रे जुषाणो अग्निराज्यस्य द्वितीयशब्दः अस्ति खलु जुषाणो। अतः अत्रापि जुषाणो ओ यः अस्ति णकारात् परतः, अग्निराज्यस्य तत्र अ इति च यः परतः वर्तते, अनयोः उभयोः प्रकृतिभावः प्राप्तः भवति, परन्तु क्षन्तव्यः पूर्वरूपं प्राप्तं भवति, परन्तु प्रकृते प्रकृतिभाव एव भवति इति भावः। ततः अग्रिमम् उदाहरणं पश्यामश्चेत्
वृष्णो अंशुभ्यां नाम वृष्णो इति शब्दः खलु उक्तः, अतः प्रकृते वृष्णो इति तस्य यः ओकारः वर्तते तस्मात् परतः अकारः अस्ति एव, अतः अत्रापि प्रकृतिभावः पूर्वरूपं प्राप्तं, परन्तु प्रकृतिसूत्रेण प्रकृतिभावः अवगन्तव्यः इति। ततः अग्रे शब्दः दृश्यते सूत्रे कः, वर्षिष्ठे इति। तस्य किम् उदाहरणं प्रकृतिदत्तं, वर्षिष्ठे अधिनाके इति। तर्हि अत्रापि वर्षिष्ठे अधि, अत्रापि वर्षिष्ठे इति एकारः अस्ति अन्ते, नाम एङ् रूपः, परतः अधि इत्यपि अस्ति, अत्रापि पूर्वरूपं प्राप्तं, परन्तु प्रकृतसूत्रेण प्रकृतिभावः एव अत्र भवति। ततः अम्बे अम्बाले अम्बिके इति अग्रे उदाहरणमत्र उच्यमानं वर्तते। आम्, नाम एते त्रयः अपि शब्दाः एते सम्बोधनान्ताः वर्तन्ते। अम्बे अम्बाले अम्बिके, तर्हि अम्बे अम्बाले अम्बाले अम्बिके इति कथञ्चिदपि अत्र वयं विग्रहं स्वीकुर्याम यदि, नाम सन्धेः स्थितिं यदि स्वीकुर्याम, तर्हि कथञ्चित् अपि अत्र यः यः पूर्वरूपसन्धिः प्राप्तः भवति सः न भवति इति भावः। अग्रे कथयति, अस्मादेव वचनात् अम्बार्थनद्योर्ह्रस्वः इति ह्रस्वो न इति, एवं खलु। अन्यथा अम्ब इति भवति खलु, अम्बार्थनद्योर्ह्रस्वः इति अस्माभिः पूर्वं पठितम्। अतः सोऽयं ह्रस्वः प्रकृते न भवति, अपि तु तत्र अम्बे इति अस्मादेव वचनात् तत्र अम्बे इति एकारः एव तत्र दृश्यते इति भावः। नाम आकारान्तः खलु अम्बा इति शब्दः, तस्य आ इत्येतस्य एत्वं यद्यपि सम्बोधने प्राप्तं भवति, परन्तु अम्बार्थनद्योर्ह्रस्वः इति विशेषविधानकारणात् प्रकृते ह्रस्वः एव भवति इति भावः। न क्षन्तव्यः, ह्रस्वः इति न, परन्तु एत्वमेव भवति इति भावः, ह्रस्वः न भवति इति अस्ति अत्रत्यः कश्चन विशेषः इति। एतत् अस्मिन् सूत्रे एतत् सूत्रगतः अयं विशेषो भवति। इदानीं वयम् अग्रिमं सूत्रमत्र पठिष्यामः। तत्र व्याख्याता अपि समग्रं सूत्रं पठन् अस्ति, मूले अपि समग्रं सूत्रं दृश्यते। समग्रं सूत्रं च इत्थं वर्तते, अङ्ग इत्यादौ च इति। तत्र अङ्गे इति सप्तम्यन्तं पदं भवति, इत्यादौ इति अपि सप्तम्यन्तं पदं भवति, च इति तु अव्ययपदं भवति। सम्यक्। प्रकृत्यान्तः पादमव्यपरे इत्यतः प्रकृत्या इत्यनुवर्तते, यजुष्युरः इत्यतः यजुषि इत्यनुवर्तते, एङः पदान्तादति इत्यतः एङः अति इति च अनुवर्तते। पश्यामः किं कः सूत्रार्थः मूले उच्यमानः अस्ति इति। व्याख्याता कथयति, अङ्गशब्दे य एङ् इति मूलं पश्यामश्चेत्, अङ्गशब्दे यः एङ् एवं खलु, तदादौ च अकारे च एङ् पूर्वः सः अतिप्रकृत्या यजुषि। विषयः अवगतः खलु। अङ्गशब्दे यः एङ्, नाम अङ्ग इत्येतस्मिन् शब्दे एङ् प्रत्याहारस्थः कश्चन वर्णः कस्माच्चित् कारणात् यदि दृश्यमानः वर्तते तर्हि सः एङ्। तदादौ च, नाम अङ्गशब्दस्य आदौ यदि कोऽपि एङ् अस्ति, अङ्गशब्दे एङ्, अङ्गशब्दस्य आदौ एङ् इति विषयभेदः अस्ति, स्फुटता उदाहरणे भविष्यति इतोपि। अकारे यः एङ्, अकारः अपि ततः परतः यदि अस्ति तर्हि यः एङ् पूर्वः, यः एङ् पूर्वः भवति सः अतिप्रकृत्या यजुषि। यजुर्वेदे तस्य अकारे परतः अति अर्थात् अकारे परतः
पूर्वं तु अत्रैव सूत्रार्थे किमुक्तम् अकारे यः एङ् नाम अकारे परतः यः एङ् भवति पूर्वः परतः न पूर्वः सः अतिपरे नाम अकारे परे प्रकृतिभावं प्राप्नोति यजुषि यजुर्वेदे। सम्यक्। उदाहरणं पश्यामः। व्याख्याता किं कथयति? प्रकृत्या भवति इति वक्ष्यमाणेन सम्बन्धः। सम्यक्। मूले उक्तं खलु प्रकृत्या। तत्र अग्रे कथयति व्याख्याता इतोपि सूत्रार्थं स्पष्टीकुर्वन् अस्ति किं तदादौ अकारे च यः एङ् पूर्व इति अत्रापि पूर्वसम्बन्धः नाम प्रकृत्या भवति इति भावः। अतिक्रान्तपरामर्शिना तच्छब्देन इति शब्दार्थमाचष्टे तस्य अङ्गशब्दस्य आदिः तदादिः तद्रूपः यः अकारः तस्मिन् परे पूर्वः यः एङ् सः इत्यर्थः। ननु अत्र चकारः किमर्थः इति चेत् शृणु। असति चकारे क्व सूत्रे अङ्ग इत्यादौ च असति चकारे अङ्गशब्दस्य एव एङ् तदादावति परतः प्रकृत्या भवति इत्यर्थः स्यात्। ततश्चाङ्गे अङ्गे इत्यत्र एव स्यात् अङ्गे अदीव्यत् इत्यत्र न स्यात्। सति तु तस्मिन् अङ्गशब्दस्य यः एङ् यत्र कुत्रचित् अतिप्रकृत्या भवति तदादौ चाति परतः यः कश्चित् एङ् सः प्रकृत्या भवति इत्ययमर्थो भवति। तेन अङ्गे अङ्गे अदीव्यत प्राणो अङ्गे इति उभयत्रापि भवति इति भावः नाम प्रकृतिभावः भवति इति। प्राणो अङ्गे अङ्गे अदीव्यत् इति। तर्हि इदानीं सूत्रार्थस्य अत्र एप्लिकेशन् कुर्वन्तु नाम तस्य अत्र समन्वयनं कुर्मः। अङ्गशब्दे यः एङ् अङ्ग इत्येतस्मिन् शब्दे यः एङ् वर्तते अङ्गे अङ्गे इत्यत्र पश्यन्तु ए इति उभयत्र एङ् अस्ति खलु। तदादौ च अकार यः एङ् तदादौ च अकारे यः एङ् एवं खलु। इदानीम् अङ्गे एतस्मात् पूर्वतः प्रथमम् अङ्गे इति यः वर्तते तस्मात् पूर्वम् एङ् अस्ति खलु। कः? प्राणो इत्यस्य ओकारः। ह्रस्वे अकारे परतः अकारे यः एङ् इत्युक्तं खलु सः अतिपरे तादृशः यः एङ् एकारः वर्तते अतिपरतः प्रकृतिभावं प्राप्नोति यजुर्वेदविषयतः। प्राणो अङ्गे अङ्गे अदीव्यत्। तर्हि अत्र अङ्गे एतस्मात् परतः एङः परतः अकारः अस्ति एव। पुनः अङ्गे प्रथमः यः अङ्गे इति शब्दः वर्तते ततः अपि पूर्वं प्रकृते एङ् अस्ति एव। अतः सर्वत्रापि अत्र प्रकृतिभावः भवति इति भावः। सम्यक्। उदाहरणं नाम सर्वं सूत्रार्थविषये सूत्रार्थसम्बन्धः सर्वविचारः यः कृतः अस्ति तं श्रुत्वा ततः परं प्रकृते उदाहरणे साक्षात् सूत्रार्थस्य समन्वयनं कर्तव्यं। तदा विषयः अयं स्फुटतां याति। अतः नाम तद् व्याख्यात्रापि यावानपि विषयः प्रकृते उक्तः तस्य सर्वस्यापि विषयस्य अयमेव अभिप्रायः वर्तते। नाम अङ्गशब्दे यः एङ् वर्तते अपि च तस्य अङ्ग इति शब्दस्य आदौ नाम ततः अपि पूर्वं यः एङ् वर्तते अनयोः द्विविधयोः अपि एङोः अथवा एतादृशस्य द्विविधस्यापि एङः तत्र यदा अत् परतः भवति अकारः परतः भवति तदा तस्य नाम प्रकृतिभावः भवति। उदाहरणम् अस्माकं पुरतः प्रकृते अस्ति एव। अग्रिमं सूत्रं वयं पठिष्यामः अग्रिमे पाठे पठिष्यामः। चिन्तयामि अद्यतनपाठः अस्माभिः अत्रैव उपसंहर्तव्यः। अग्रिमं सूत्रम् अग्रिमं च विषयमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरान्
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैदिकीप्रक्रिया इत्याख्यस्य प्रकरणस्य षष्ठस्य अध्यायस्य अस्माकं क्रमे एषः द्वितीयः पाठः तत्र सम्पन्नतां गतः। अग्रिमपाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः।